श्री शनि स्तोत्रम्। ओम शनेश्वरः सदाकारी छायाभुः सूर्यनन्दनः मार्तण्डजो यमः सौरिः पंगुश्च ग्रहनायकः ब्रह्मण्यो कुरधर्मज्ञो नीलवर्णो जनोद्धुतिः द्वादशेतानि नामानि त्रिसन्ध्यं यः पठे नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वापस्वन्तर्दशासु च मन्दः कृष्णनिभस्तु पश्चिमुखः सौराष्ट्रकः काश्यपः स्वामी नक्रभकुम्भयोर्बुधसितो मित्रे समशाङ्गिराः स्थानं पश्चिमदिक्प्रजापतियमो देवो धनुशासनः षट्त्रिस्थः शुभकृच्छ्रनी रविसुतः कुर्यात् सदा मङ्गलम्। आवाहनं न जानामि विसर्जनं पूजामनेव हि जानामि क्षमस्व परमेश्वर। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर यत् पूजितं मया देव परिपूर्णं तदस्तु मे। को न नीलां जनप्रख्यं मन्दचेष्टा प्रसारिणं छायामार्तण्डसम्भूतं तं नमामि शनेश्वरम्। यः पुरा राज्यभ्रष्टाय नलाय प्रददोऽखिलं स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्वरम्। नमोऽर्कपुत्राय शनेश्वराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मनुष्यत्वे फलप्रदो मे भव सूर्यपुत्रम्। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनेश्वराय क्रूराय सिद्धिबुद्धिप्रदायिने यभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेयकौशिकशापि पिप्पलादो महामुनिः शनेश्वरकृता पीडा न भवति कदाचनम्। क्रोडस्थपिङ्गलो बभ्रुः कृष्णो रौद्रन्तको यमः शौरिः शनेश्वरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि पातरुत्थाय यः पठेत् तस्य शौरेः कृता पीडा न भवति कदाचनम्। ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजामहिषी तुरंगमा नामामि शनिभार्याया नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुखसौभाग्यं वर्धते। श्री शनी स्तोत्रम संपूर्णम। जर तुम्ही व्हिडिओ इथपर्यंत पाहिला असेल तर व्हिडिओला लाईक करा, चॅनलला सबस्क्राईब करा, शेअर करा, कमेंट करा. धन्यवाद.